जात वेद से सुनवा बसो ममराति यतो निदहाति वेदः सनः परिषदति दुर्गानि विश्वानामेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैलोचनीम् कर्म फलेषु जुष्टा दुर्गान् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न पूर्वी भवा तोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुम् न नावा दुरिताधिपर्षि अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकम् भोध्यविता तनूना पृतनाजितगुम् सहमानमग्निमुग्रगुम् हुवेम परमा सधस्तात् स नः परिषदति दुर्गाणि विश्वाक्षामद्येव अतिदुरितात्यग्निः प्रत्नोषि कमेभ्य अध्वरेषु सनाश्च होता नव्यत्यशत्सि स्वाञ्चाग्ने तनुवम् विप्रयस्वास्मभ्यम् च सौभगमायजस्व ॐ कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गि प्रचोदयात् ॐ कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गि प्रचोदयात्।